सूर्यरमणरूपं यतः सर्वं जगदेतद्विवर्तते। इदानीं भूषणसारे लकारार्थनिर्णयः अत्र दर्पणव्याख्या तत्र एवञ्च वर्तमानत्वाक्रान्तक्रियाणां स्पष्टमेव अप्रत्यक्षत्वं तत उपलभ्यते। इत्युक्ते इतः पूर्वं किमुक्तं, क्रिया विद्यते किल, क्रिया तावत् अत्यन्तम् अपरिदिष्टा एव। अवयवशः द्रष्टुं शक्नुमः इति एकः वादः, तदपि गतपाठे गत अनुच्छेदे तत् तिरस्कृतं। किमित्युक्त्वा अवयवः अपि किञ्चित् समुदायात्मकः एव, किञ्चित् समुदायरूपः एव। अनेक भिन्न अवयवसमुदायरूपः एव अवयवः। इदानीम् अधिश्रयणम् इति एकः अवयवः इति वयं वदामः, तदपि अधिश्रयणम् अनेक अवयवविशिष्टः समुदायः एव। अतः साक्षात् अधिश्रयणस्यापि प्रत्यक्षविषयत्वं नास्ति। एवञ्च वर्तमानत्वाक्रान्तक्रियाणां याः क्रियाः वर्तमानत्वकाल आक्रान्ताः सन्ति, इत्युक्ते वर्तमानकालीनाः सन्ति, वर्तमानत्वावच्छिन्नाः सन्ति, तासां क्रियाणां स्पष्टमेव अप्रत्यक्षत्वं तत उपलभ्यते। पूर्वोक्तविचारात् अप्रत्यक्षत्वम् उपलभ्यते। तर्हि पश्यमृगो धावति इत्यादौ, पश्यमृगो धावति इत्यत्र त्वया किमुक्तं, पश्य मृगः, पश्य इति तिङन्तं, मृगो धावति इत्यपि तिङन्तम्। एकस्य तिङन्तस्य वाक्यस्य अन्यस्मिन् तिङन्ते वाक्ये कथमन्वयः, वाक्येन साकं कथमन्वयः इति प्रश्नः। तदानीम् उक्तम् अस्माभिः, मृगो धावति इत्यस्य मृगधावनम् इत्यर्थः। न केवलम् अत्र, सर्वत्र वाक्यस्य एवमेव अर्थः कर्तव्यः इति वैयाकरणाः। देवदत्तः पचति इत्युक्ते देवदत्तपाकः इत्यर्थः। यज्ञदत्तः पठति इत्युक्ते यज्ञदत्तपठनम्। अवगतं वा? व्यापारमुख्यविशेषिकशाब्दबोधः, व्यापारमुख्यविशेषिकशाब्दबोधे अङ्गीकृते एव एकः वाक्यार्थः अन्यस्मिन् वाक्यार्थे अन्वेतुं प्रभवति। कथम्? अत्र पश्य, मृगो धावति इत्यस्य मृगधावनम् इत्यर्थः। पश्य इत्युक्ते तत्र कर्माकाङ्क्षा विद्यते। पश्य इत्यत्र दर्शनक्रियायां किं कर्म इति प्रश्नः। समीपे सन्निहितं किम् अस्ति? मृगधावनम् इति विद्यते। एवञ्च मृगधावनम् इत्यस्य तावत् कर्मत्वेन तत्र अन्वयः। तर्हि मृगधावनं पश्य इति एवम् एकवाक्यता। यद्यपि आपाततः श्रवणसमये पश्य एकतिङ् वाक्यम् इति अस्ति, तर्हि पश्य इति एकतिङन्तम् एकतिङ् विशिष्टं विद्यते, तत् पृथक् वाक्यं। मृगो धावति इत्युक्ते तत् एकतिङन्तविशिष्टं विद्यते, अतः तत् पृथक् वाक्यम् इति आपाततः जानाति। परन्तु एकतिङ् वाक्यम् इत्युक्ते यद्यपि भिन्नवाक्यत्वं विद्यते तिङन्तत्वम् आदाय, तथापि मृगो धावति इति वाक्यस्य वाक्यार्थस्य पश्य इति वाक्यार्थे अन्वयात् भिन्नवाक्यत्वं नास्ति, उभयोः समानवाक्यत्वमेव। तदेव एकवाक्यता इत्युच्यते। एकवाक्यता इत्युक्ते पृथग्वाक्यत्वेन यत् वाक्यं परिगण्यते तद्वाक्यार्थः तावत् अन्यस्मिन् वाक्यार्थे अवयवत्वेन अन्वेति, कर्मत्वेन प्रकृते अन्वेति। इदमेव वयं कुत्र धात्वर्थनिर्णयप्रकरणे इदमेव बहुवारं वयं वदामः। भाष्यकारसम्मत एकवाक्यता न सिद्ध्येत् इति वयं वदामः। पश्यमृगो धावति इत्यत्र भाष्यकारस्य प्रतिपादनशैली कथं विद्यते इत्युक्ते तत्र मृगधावनं पश्य इति अस्मिन्नेव अर्थे तात्पर्यं विद्यते। तत्तावत् व्यापारमुख्यविशेषकशाब्दबोधे अङ्गीकृते एव तत् सङ्गच्छते इति उक्तं। भवतः तत्सर्वं गच्छतु, इदानीं प्रकृतमनुसरामः। तर्हि तत्र किमुक्तं त्वया, मृगस्य धावनं पश्य इत्युक्ते धावनं नाम किं? व्यापारः। धावनं पश्य इत्युक्ते दर्शनविषयः भवति धावनं।
इदानीं प्रकृते इतः पूर्वतनपाठे किम् उक्तं समुदायरूपः अपि व्यापारः साक्षात्कारविषयः न भवति अवयवरूपः अपि न भवति किं कारणम् इत्युक्ते अवयवस्य वस्तुतः समूहरूपत्वात् अनेकावयवविशिष्टत्वात् अनेकावान्तर अवयवविशिष्टत्वात् तर्हि तथा गाम्भीर्येण त्वया साधितं मृगस्य धावनं पश्य इति यदि धावनं दृष्टियोग्यं नास्ति तर्हि तत् कथम् इति पृच्छति तद्वदति पश्यमृगो धावति इत्यादौ तु दृशिः ज्ञानार्थकः इति वदति पश्य इत्युक्ते तत्र दर्शनप्रत्यक्षं न तत्र विवक्षितं पश्य इति शब्दस्य ज्ञानमित्यर्थः मृगधावनं जानीहि इत्यर्थः दृशिः ज्ञानार्थकः तर्हि इत्युक्ते पश्यतु ओय् पश्य इत्युक्ते तदपि एकं ज्ञानमेव पश्य इत्युक्ते ज्ञानमेव किल इत्युक्ते ज्ञानानुकूलः दर्शनव्यापारः इत्युक्ते मृगधावनविषयकः व्यापारः सच्च तत्र ज्ञानानुकूलः सः अस्ति अवगतं वा अथवा मृगधावनविषयकज्ञानानुकूलः व्यापारः अवगतं वा मृगधावनस्य कुत्र अन्वयः ज्ञाने अन्वयः ज्ञानरूपफले अन्वयः तदनुकूलः व्यापारः एवम् अङ्गीकारे किं भवति तत्र ज्ञानं विद्यते किल ज्ञानं तावत् पश्य इत्युक्ते तत्र चक्षुरिन्द्रियव्यापारेण यत् ज्ञानं भवति तदेव ज्ञानं पश्य इत्यत्र सामान्यतया विवक्ष्यते पश्य इत्युक्ते चक्षुरिन्द्रियेण ज्ञानं सम्पादयत्येव किल अर्थः पारुन अर्थं कण्णुनाल ஞானத்தை சம்பாதி அப்படின்னு அர்த்தம் கேளு அப்படின்னா காதின் வாயிலாக ஞானத்தை சம்பாதி தெரிஞ்சுக்கோ கண்ணின் மூலமாக தெரிஞ்சுக்கோ காதின் அதான அர்த்தம் இப்போ சர்வத்திர ஞானம் ஏவ தத்ர परन्तु पश्य इत्युक्ते दर्शनव्यापारस्य मुख्यत्वं विद्यते अयं किं वदति व्याख्याकारः तत्र दर्शनव्यापारः न विवक्षितः सामान्यज्ञानमेव विवक्षितं तर्हि मृगधावनविषयकज्ञानं सम्पादय चक्षुरिन्द्रियद्वारा इति न तत्रापि चक्षुरिन्द्रियद्वारा इत्युक्ते एव विरोधः कः विरोधः तत्र चक्षुरिन्द्रियद्वारा ज्ञानम् इत्युक्ते साक्षात्कारः प्रत्यक्षज्ञानविषयं कुरु जानि अत्र तावत् अवयवः प्रत्यक्षविषयः न भवति इति विचारः परस्परं विरोधः इदानीम् अहं वदामि केनापि प्रकारेण तत् जानातु जानीहि तत् एवम् एकः अर्थः कस्य पश्यमृगो धावति इत्यस्य इदानीं तावत् विरोधः नास्ति तत्र पश्य इत्यस्य चक्षुरिन्द्रियद्वारा साक्षात्कारं कुरु इत्युक्ते एव किल भेदः साक्षात्कारम् इत्युक्ते प्रत्यक्षज्ञाने तात्पर्यं नास्ति सामान्यज्ञाने तात्पर्यम् अवगतं तत्र मृगकर्तृक धावन विषयक ज्ञानं ज्ञानानुकूल व्यापारं कुरु इत्यर्थः अवगतम् एवं तच्च साक्षात्काररूपः इति न अभिप्रेतम् अतः विरोधः न केनापि प्रकारेण एप्पडिया तेरिंजुकोडा नी अव्वளவுதான் मृगकर्तृक धावन विषयक ज्ञानं ज्ञानानुकूल व्यापारं कुरु ज्ञानानुकूल कोऽपि अस्तु तद् अनुमानमपि भवितुमर्हति किल प्रत्यक्षम् इति स्वीकारे एव प्रत्यक्षविषयत्वं न भवति इति किञ्च तत्रापि पश्यतु चक्षुरिन्द्रियद्वारा ज्ञानं सम्पादनीयम् इत्युक्ते एव किल क्लेशः अन्येन प्रकारेण इत्युक्ते तत् किं भवति श्रोत्रद्वारा भवति वा भवतु श्रोत्रद्वारा मृगः धावति इति तद्
तादृशशाब्दबोधः अस्मात् वाक्यात् न वक्तुं शक्यते कुतः पश्य इति तत्र तावत् तात्पर्यानुरोधेन यद्यपि पश्य दृश्य इति धातोः तावत् चक्षुरिन्द्रियद्वारा यः व्यापारः तस्मिन्नेव व्यापारे दृश्यधातोः शक्तिः विद्यते तथापि कुत्रचित् अस्माभिः विवक्षानुरोधेन अन्यः अर्थः स्वीक्रियते अस्माभिः एवं किल एवञ्च तत्र दर्शनरूपव्यापारः न अभिप्रेतः ज्ञानसामान्यमेव अनुकूलव्यापारः एव अभिप्रेतः इति वदन्ति तर्हि मृगकर्मकधावना मृगकर्तृक अस्माकं व्यवहारे तथा भवति किल इदानीं इदानीं पश्यतु इदानीं रसः वयं सारः रसमिति वदामः किल सारः समीचीनः अस्ति वा इति दृष्ट्वा वदतु इति वदामि तत्र दृष्ट्वा इति शब्दस्य दृष्ट्वा वक्तुं शक्नोति वा नास्ति किल वस्तुतः दृश्धातोः यः अर्थः चक्षुरेन्द्रियद्वारा एव यः व्यापारः सम्पादनीयः तं व्यापारं त्यजति परन्तु रसनेन्द्रियद्वारा ज्ञात्वा तत्र सर्वत्र अस्ति दृष्ट्वा इत्युक्ते ज्ञात्वा इत्यर्थः बहुत्र अस्ति இது நல்லா இருக்க கொஞ்சம் பார்த்து சொல்லுன்றோம் பாட்டு நல்லா இருக்க கொஞ்சம் பார்த்து சொல்லண்டா அப்படின்றோம் பார்த்துன்ற சப்தா வித்தியதே பிரயுஜ்யதே தத்வத் அത്ര பத்தியா இப்போ கூட பாரு உனக்கு ஒரு உதாரணம் சொன்னால் தான் நம்பிக்கை வருது இல்லையா சாமானியतया ग्रन्थः मम पंक्तिः नास्ति मम वचनं नास्ति पश्य मृगोधावती इत्यादौ तु दृशिः ज्ञानार्थकः சொன்னாலும் வரமாட்டேன்றது நமக்கு லவ் அதான் एवञ्च व्यवहारे यानि उदाहरणानि सन्ति शास्त्रकाराः एवमेव वदन्ति स्वकीयसिद्धान्तस्थापनाय कश्चन रज्जुसर्पः शुक्तिरजतम् इत्यादि यद्यपि वाक्यं विद्यते तत्र सिद्धान्तस्य स्थापनं तावत् वाक्यद्वारा एव परन्तु केवलवाक्यार्थे ज्ञाते विश्वासः न भवति इति कृत्वा अथवा स्पष्टता न भवति कदाचित् विश्वासः न भवति इति कृत्वा दृष्टान्तादयः प्रदर्श्यन्ते परन्तु केवलदृष्टान्तैः केचन स्वकीयसिद्धान्तं स्थापयन्ति तदपि साधु न இவன் உதாரணத்தை காமிச்சுட்டே போயிட்டே இருக்கான் இன்றைக்கி இருக்கக்கூடியவெல்லாம் அப்படி தான் பண்ணுறான் இன்றைக்கி இருக்கக்கூடியவாள் இதான் என்ன சிரமம்னா யாரெல்லாம் பெரிய பெரிய இவெல்லாம் இருக்காளோ பெரிய பெரிய மடங்கள்லாம் வச்சுட்டு பெரிய பெரிய இன்ஸ்டியூஷன் வச்சுட்டு பண்ணுறாளோ இவெல்லாம் பார்த்தா வாக்கியமே இருக்க மாட்டேங்குது சார் இவன் நிறைய ஒரு செல்ஃபோனை திஷ்டாந்த காமிச்சிட்டு அது இதுலேயே போயின்னு இருக்கு கடைசியில் நாமளும் ஆஹா செல்ஃபோன் நல்லா இருக்குல்ல அப்படி நம்ம பிராச்சீன மதம் என்னென்னா வாக்கியம் பிரமாணம் சப்தம்தான் பிரமாணம் ஸ்பஷ்டார்த்தமேவ திருஷ்டாந்தாக பவேது புரிஞ்சுதா உங்களுக்கு இன்றைக்கி எப்படி இருக்குது கேவல திருஷ்டாந்தாக திருஷ்டாந்தைஹி சித்தாந்தாக ஏவஞ்சா அவன் இஷ்டத்துக்கு ஸ்தாபனம் பண்ணலாம் இப்போ அப்படி ஆயிடுது ஓகே வித்தியாசம் புரியணுன்றதுக்காக சொன்னோன்னா திருஷிஹி ஞானார்த்தகா இது இதம் ஏகம் சமாதானம் அथवा धावति वा फलपरः इति पश्य मृगो धावति इत्युक्ते मृगस्य धावनव्यापारं पश्य इति न अर्थः मृगस्य स्वामिन् धावनरूपं व्यापारं पश्य इत्युक्ते एव दोषः धावनरूपव्यापारः कदापि साक्षात्कारविषयः न भवितुमर्हति इति आक्षेपः अहं वदामि तत्र धावति इत्यस्य वैयाकरणानां सिद्धान्तः कः धात्वर्थमुख्यविशेषकशाब्दबोधः धातोः कति अर्थाः सन्ति द्वौ अर्थौ स्तः एवञ्च सत्यम् एवञ्च धात्वर्थः इत्युक्ते व्यापारोपि प्रधानः भवितुमर्हति कुत्रचित् फलमपि प्रधानं भवितुमर्हति एवञ्च प्रकृते मृगो धावति इत्यस्य मृगस्य धावनव्यापारं पश्य इति न मृगकर्तृकधावनरूपव्यापारजन्यम् उत्तरदेशसंयोगरूपं फलं पश्य इत्यर्थः इदानीं व्यापारविषये एव किल विप्रतिपत्तिविषयः कः व्यापारः विप्रतिपत्तिविषयः फलं नास्ति तर्हि तद्भवतु पार्रा ஐயோ இவ்வளோ சீக்கிரம் அந்த இடத்த போய் ரீச் பண்ணிட்டான்றது मृगस्य धावनं पश्य इत्युक्ते धावनं दृष्टिगोचरः न भवति इति कृत्वा धावनजन्यं फलं पश्य एकस्मिन्नेव क्षणे तावन्तं दूरं तावत् सः प्राप्तवान् प्राप्तिरूपफलं पश्य
பிராப்தி ஐயோ ரீச் ஆகிட்டான்டா அதுக்குள்ளன்றான். இது ரொம்ப நல்லா இருக்குன்ற நான். ஏன்னா ரீச்சை வச்சு தான் நாமளே தாவனத்தை ஒரு தாவனம் இருக்கா. தாவனம் விசிஷ்டம் இது கதம் வதாமः फलं दृष्ट्वा एव. एकं पश्यतु तत्र एकं किमस्ति टीवी अस्ति मानिटर् अस्ति तत्र तावत् कार्टून् पश्यामः. कार्टून् मध्ये मृगः धावति शीघ्रं धावति स्थानं तावत् नागतं. तर्हि अय्यो शीघ्रं गच्छति मृगः इति कोऽपि वदति वा? वदति. புரியுது. அவன் கார்ட்டூன் பார்க்கும்பொழுது டப்பக்கு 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 டப்பக்குன்னு இதை மட்டும் காமிச்சினே இருக்கான். 10 நிமிடம் போர் அடிக்குதுன்றோம். ஸ்பீடாக ஓடுதுன்னு ஸ்பீடாக. அப்போ ரிசல்ட்டு வச்சுட்டு தான் தாவனத்துக்கே வைசிஷ்டியம் வருது. அப்போ ரிசல்ட்டுன்னு இந்த பட்சம். சரியா? धावति हि वा फलपरः इति न कश्चित् दोषः. अपि एतावता किं साधितं पश्यमृगो धावति इति प्रयोगः अपि साधुः. व्यापारः किं साक्षात्कारविषयः न भवति इत्यपि साधुः उण्टान्. एदा शास्त्रकाराः. हलो किंच अवयवस्य प्रत्यक्षत्वे प्रकृतः कटम् इत्यादौ अवयवातीतत्वेन समुदायातीतत्वम् आदाय ताद्युपपादनवत् अवयवप्रत्यक्षत्वेन समुदायप्रत्यक्षत्वम् आदाय परोक्षे इत्यस्य चारितार्थ्ये भाष्यस्थपूर्वपक्षस्य निर्दलत्वापत्तिः इति अपरितोषात् मतान्तरमाः व्यापाराविष्टानाम् इति. एतावत्पर्यन्तं किम् उक्तं? वस्तुतः अत्रापि किं प्रतिपाद्यते इत्युक्ते अवयवः प्रत्यक्षविषयः न भवति इत्येव सिद्धान्तः. अवयवः प्रत्यक्षविषयः भवति इति यदि अङ्गीक्रियते तर्हि भाष्यविरोधः भवति. अयमेव सारभूतः विषयः. पश्यमृगो धावति इति न, अन्यद्भाष्यम्. अवगतं वा? एवञ्च किम् अस्माभिः नाश्रयणीयम्? अवयवः साक्षात्कारविषयः इति न आश्रयणीयम्. इतः पूर्वं किमुक्तं? तत्र क्रिया नाम इयम् अत्यन्तम् अपरिदृष्टा न हि पिण्डीभूता निदर्शयितुं शक्या इति वाक्यस्य कथम् अर्थः वर्णितः? पिण्डीभूतत्वेन एव क्रियायाः दर्शनविषयत्वं नास्ति, अवयवशः दर्शनविषयत्वम् अस्ति इति व्याख्यातं किल. व्याख्यानं समीचीनं भाति, परन्तु तदपि व्याख्यानम् असमीचीनमेव. यदि केनापि प्रकारेण अवयवस्य दृष्टिगोचरत्वं भवति इति अङ्गीकुर्मः तर्हि कुत्रचित् तप्रत्ययविषये तावत् भाष्ये या आपत्तिः कृता सा तावत् न संगच्छते. अतः कः सिद्धान्तः? अवयवः प्रत्यक्षविषयः नास्ति. तर्हि क्रियानामेयम् अत्यन्तापरिदृष्टा इत्युक्ते सर्वा अपि क्रिया समुदायरूपा क्रिया वा भवतु तद्वत् अवयव उपाक्रिया वा भवतु. पिण्डीभूता इत्यस्य पिण्डीभूता इत्युक्ते समूहत्वं क्रियायाः सर्वथा न भवति इत्युक्ते अवयवक्रिया इति या अस्माभिः उच्यते सा तस्याः अपि समूहत्वं तस्याः अपि किम् अवान्तर अवयवाः अवश्यं भवेयुः. यदि अवान्तर अवयवाः भवेयुः तर् पिण्डीभूतत्वं भवति. अवयव अवान्तरव्यापारस्य पिण्डीभूतत्वं वर्तते. इल्ल पिण्डीभूतायाः न हि पिण्डीभूता निदर्शयितुं शक्या. पिण्डीभूता तर्हि तस्य निदर्शनं प्रत्यक्षज्ञानविषयत्वं न भवति इति. तर्हि क्रिया इत्युक्ते बहवः व्यापाराः तत्र भवन्ति. तर्हि तत्र तावत् पिण्डीभूताय क्रिया वर्तते इति कारणात् प्रत्यक्षज्ञानविषयत्वं न भवति. अवान्तरव्यापारः स्वीक्रियते अधिष्ठेनं तत्रापि बहवः एवं वदतु सा. पिण्डीभवनं न सम्भवति इति वदतु. पिण्डीभवनं क्रियायाः क्रियाविषये पिण्डीभवनम् इति न भवति इति वदतु. न भवति इति वदतु. किं कारणम् इत्युक्ते स्फोटविषये यः वादः स एव. क्रिया नाम क्षणिकः. यद्वस्तु
किञ्चित् कालपर्यन्तम् अनुस्यूततया तिष्ठति अथवा यानि वस्तूनि किञ्चित् कालपर्यन्तम् अनुस्यूततया तिष्ठन्ति तेषां वस्तूनामेव पिण्डीभवनं सम्भवति। इदानीं तावत् एकैकस्मिन्नेव क्षणे एकैका क्रिया तावत् नष्टा यदि भवति तर्हि पिण्डीभवनं न भवति किल, अवगतं वा? इदानीं समाप्तं वा? एवं च पिण्डीभवनं न भवति। अवयवः इति विद्यते किल, एकस्य अवयवस्य प्रथमक्षणे यः अवयवः विद्यते तादृश एकक्षणावच्छिन्नक्रियायाः दृष्टिविषयत्वं भवति किल इति पृष्टे तदानीं वदति एकक्षणावच्छिन्ना इति या क्रिया विद्यते सा अपि एकरूपा नास्ति, सापि एकत्वावच्छिन्ना नास्ति, तस्यामपि अवान्तरव्यापाराः सन्ति इति कृत्वा कदापि एतासां क्रियाणां पिण्डीभवनं नाम समूहत्वमेव न भवति। एकैकस्यामपि क्रियायां तावत् अवान्तरव्यापाराणां सत्वात् अनवस्था भवति, अतः सर्वथा दर्शनविषयत्वमेव नास्ति इति वदतु। पिण्डीभूतस्यैव दर्शनविषयत्वं भवति इति पिण्डीभवनं न सम्भवति किल। एवञ्च नो पश्यतु, इदानीं किमर्थम् एवम् आरब्धवान्? पिण्डीभूतायाः क्रियायाः तावत् दर्शनविषयत्वं न भवति, अवयवक्रियाणां तावत् दर्शनविषयत्वं भवति इति प्रतीतिः भवति किल, इति व्याख्यानं कृते किल, तदपि न भवति इति वक्तव्यं। இல்லையா? அதுதான் நாம் இப்போ சொல்ல வரணும். அதுதான் சொல்ல வந்தோம். நஹி பிண்டீபூதத்வ அசம்பவாத் தஸ்ய தர்சன விஷயத்வம் நாஸ்தி அவயவशः भवतु इत्युक्ते अवयवत्वेन यः व्यापारः यः कश्चन अङ्गीक्रियते सोऽपि कथं विद्यते इत्युक्ते तत्रापि अवान्तरव्यापाराः सम्भवन्ति। एवं च सर्वथा दर्शनयोग्यता एव नास्ति इति वक्तव्यं। सरिया इन्नु कोन्चन विचारं पण्णि कदा अदक्के क्लेशं उंटुदल्ल। अतः किम् उच्यते तर्हि प्रत्यक्षं कथं भवति? व्यापाराविष्ट साधनानामेव प्रत्यक्षत्वं परोक्षत्वं। पश्यतु, शास्त्रे परोक्षे इति सूत्रम् आरब्धं। परोक्षत्वं किन्निष्ठम् इति इदानीं विचारः। சரி, அது எப்படியா போட்டு நம்ம வேலையை பார்க்கலாம்னு சொல்ல முடியாது. இங்கே ஆரம்பித்ததே பரோக்ஷே इति उक्तं। तर्हि तत्र धात्वर्थव्यापारे व्यापारनिष्ठपारोक्ष्यम् आदाय लिट्लकारः, लिटेव अत्र लिट्लकारः इत्युक्ते परोक्षत्वं कुत्र न सम्भवति? व्यापारे। यदि प्रत्यक्षत्वं सम्भवति तदानीमेव परोक्षत्वं। तत्र साक्षात्कार अविषयत्वम् इति विद्यते। तर्हि साक्षात्कारविषयत्वे सति प्रत्यक्षत्वं, साक्षात्कार विषयत्व अभावे सति किं? परोक्षत्वम्। एतत् सर्वं योग्यतायां सत्यामेव साक्षात्कार विषयत्वं साक्षात्कार अविषयत्वम् इति। वस्तुतः साक्षात्कार योग्यमेव यदि नास्ति, सर्वथा योग्यता एव यदि नास्ति, तर्हि साक्षात्कार विषयत्वम् इति एकं न सिद्ध्यति। साक्षात्कार विषयः इति यदि एकः पदार्थः न सिद्ध्यति तर्हि तद्भिन्नः कथं सिद्ध्यति? सिद्ध्यति। इदानीं तावत् परोक्षे इति त्वया प्रयुक्तं, तर्हि परोक्षपदार्थस्य कः अर्थः इत्युक्ते तत्र परोक्षत्वस्य व्यापारेण अन्वयः व्यापाराविष्टसाधनेषु अन्वयः। व्यापाराविष्टसाधनानि इत्युक्ते व्यापाराविष्टत्वेन साधनानां पारोक्ष्यम् अथवा प्रत्यक्षत्वम् इत्युक्ते सः कदाचित् गतवान्। इदानीं गमनसाधनं किं? पादौ। इदानीं गमन अनन्तरम् अत्र आगत्य उपविशति। इदानीं साधनप्रत्यक्षं मम भवति, अहं पादौ पश्यामि। तर्हि इदानीं वर्तमानकालः वा भूतकालः वा इति सन्देहः भवति किल। तत्र किं व्यापाराविष्टत्वेन साधनस्य इत्युक्ते साधनं किं प्रकृते पादौ एव साधने। साधनप्रत्यक्षसमये
प्रत्यक्षविषयत्वं कस्य इत्युक्ते पादयोः एव प्रत्यक्षविषयत्वं न तु व्यापारस्य प्रत्यक्षविषयीभूतयोः पादयोः कथं दर्शनं स्यात् व्यापाराविष्टत्वेन यदि दर्शनं तदानीं प्रत्यक्षत्वं व्यापाराविष्टत्वेन इत्युक्ते तत्र व्यापारसहितत्वेन पादयोः दर्शनं तदानीं तावत् किं प्रत्यक्षत्वं व्यापाररहितत्वेन यदि तदानीं पारोक्षम् इत्येवम् अङ्गीकारः दूरदर्शनम् अवगतं वा इदानीं पश्यमृगोधा इदानीं तद् एकम् अनुच्छेदं त्यजामि अहं व्यापाराविष्टानां क्रियानुकूलसाधनानामेव अत्र पारोक्ष्यं साधनानि क्रियानुकूलानि भवेयुः व्यापाराविष्टानि अपि भवेयुः व्यापारसहितत्वेन एवं न अयं पादः पुराकाले व्यापारसहितः आसीत् इति एवं न प्रत्यक्षसमये व्यापारविष्टत्वं स्यात् एवं च अतीते इति उपरि गच्छति एकः अनुच्छेदः पाठनीयः मध्ये अनन्तरं पाठयामि